श्रीरामहृदयस्तोत्रम्। श्रीगणेशाय नमः। श्रीमहादेव उवाच। ततो रामस्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मनाम्। आकाशस्य यथा भेदः त्रिविधो दृश्यते महान्। जलाशये महाकाशः तदवच्छिन्न एव हि। प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यम् एकं पूर्णमथापरम्। आभासस्त्वपरं बिम्ब भूतमेवं त्रिधा चितिः। सावासबुद्धेः कर्तृत्वम् अविच्छिन्ने विकारिणी। साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः। आभासस्तु मृषा बुद्धिः अविद्या कार्यमुच्यते। अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः। अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते। तत्त्वमस्यादिवाक्यैश्च सावासस्याहमस्तथा। ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः। तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तः मद्भावायोपपद्यते। मद्भक्तिविमुखानां हि शास्त्रगर्तेषु मुह्यताम्। न ज्ञानं न च मोक्षः स्यात् तेषां जन्मशतैरपि। इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात् कथितं तवानघ। मद्भक्तिहीनाय शठाय न त्वया दातव्यमैन्द्रादभिराज्यदोऽधिकम्। इति श्रीमद् अध्यात्मरामायणे बालकाण्डे श्रीरामहृदयं सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। श्रीरामकवचम्। अगस्तिरुवाच। आचानुबाहुमरविन्ददलायताक्षम् आजन्मशुद्धरसहासमुखप्रसादम् श्यामं गृहीतशरचापमुदाररूपं रामं स राममभिराममनुस्मरामि। अस्य श्रीरामकवचस्य अगस्त्यऋषिः, अनुष्टुप् छन्दः, सीतालक्ष्मणोपेतः श्रीरामचन्द्रो देवता, श्रीरामचन्द्रप्रसादसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। नीलजीमूतसङ्गाशं विद्युद्वर्णाम्बरावृतं कोमलाङ्गं विशालाक्षं युवानमतिसुन्दरं सीतासौमित्रिसहितं जडामुकुटधारिणं सासितूणधनुर्बाण पाणिं दानवमर्दनं। यदा चोरभये राज भये शत्रुभये तथा ध्यात्वा रघुपतिं क्रुद्धं कालानलसमप्रभं क्षीरकृष्णाजिनधरं भस्मोधूलितविग्रहम् आकर्णाकृष्टविशिख कोदण्डभुजमण्डितम्। रणे रिपून् रावणादीं तीक्ष्णमार्गणवृष्टिभिः संहरन्दं महावीर मुग्रमैन्द्ररथस्थितं लक्ष्मणाद्यैर्महावीरैः वृतं हनुमदादिभिः सुग्रीवाद्यैर्महावीरैः शैलवृक्षकरोद्यतैः वेगात्कराळहुङ्कारैः बुभुक्कारमहारवैः नदद्भिः परिवादद्भिः समरे रावणं प्रति श्रीरामशत्रुसङ्घान्मे हनमर्दय घादय भूतप्रेतपिशाचादीन् श्रीरामाशु विनाशय। एवं ध्यात्वा जपेत् राम कवचं सिद्धिदायकं सुतीक्ष्णवज्रकवचं शृणु वक्ष्याम्यनुत्तमम्। अथ कवचम्। श्रीरामः पातु मे मूर्ध्नि पूर्वे च रघुवंशजः दक्षिणे मे रघुवरः पश्चिमे पातु पावनः उत्तरे मे रघुपतिर्भालं दशरथात्मजः भ्रुवोर्दूर्वादलश्यामः तयोर्मध्ये जनार्दनः श्रोत्रं मे पातु राजेन्द्रो दृशौ राजीवलोचनः घ्राणं मे पातु राजर्षिः घण्टौ मे जानकीपतिः कर्णमूले खरध्वंसी भालं मे रघुवल्लभः जिह्वा मे वाक्पतिः पातु दन्तपङ्क्ती रघूत्तमः ओष्ठौ श्रीरामचन्द्रो मे मुखं पातु परात्परः कण्ठं पातु जगद्वन्द्यः स्कन्धौ मे रावणान्तकः धनुर्बाणधरः पातु भुजौ मे वालिमर्दनः सर्वाण्यङ्गुलिपर्वाणि हस्तौ मे राक्षसान्तकः वक्षो मे पातु काकुत्स्थः पातु मे हृदयं हरिः स्तनौ सीतापतिः पातु पार्श्वं मे जगदीश्वरः मध्यं मे पातु लक्ष्मीशो नाभिं मे रघुनायकः कौसल्येयः कटी पातु पृष्ठं दुर्गतिनाशनः गुह्यं पातु हृषीकेशः सक्थिनी सत्यविक्रमः ऊरू शार्ङ्गधरः पातु जानुनी हनुमत्प्रियः जङ्घे पातु जगद्व्यापी पादौ मे ताडगान्तकः सर्वाङ्गं पातु मे विष्णुः सर्वसन्दीननामयः ज्ञानेन्द्रियाणि प्राणादीन् पातु मे मधुसूदनः पातु श्रीरामभद्रो मे सप्तादीन् विषयानपि द्विपदादीनि भूतानि मत्सम्बन्धीनि यानि च जामदग्न्यमहादर्प दलनः पातु तानि मे सौमित्रिपूर्वजः पातु वागादीनीन्द्रियाणि च रोमाङ्गुराण्यशेषाणि पातु सुग्रीवराज्यदः वाङ्मनोबुद्ध्यहङ्कारैः ज्ञानाज्ञानकृतानि च जन्मान्तरकृतानीह पापानि विविधानि च तानि सर्वाणि दग्ध्वाशु हरकोदण्डगण्ठनः। पातु मां सर्वतो रामः शार्ङ्गबाणधरः सदा। इति श्रीरामचन्द्रस्य कवचं वज्रसंमितं गुह्यात् गुह्यतमं दिव्यं सुतीक्ष्णमुनिसत्तम। यः पठेत् शृणुयात् वापि श्रावयेत् वा समाहितः स याति परमं स्थानं रामचन्द्रप्रसादतः। महापातकयुक्तो वा गोघ्नो वा भ्रूणः तथा श्रीरामचन्द्रकवच पठनात् शुद्धिमाप्नुयात्। ब्रह्महत्यादिभिः पापैः मुच्यते नात्र संशयः। भो सुतीक्ष्ण यथा पृष्टं त्वया मम पुरा शुभं तथा श्रीरामकवचं मया ते विनिवेदितं। तथा श्रीरामकवचं मया ते विनिवेदितम्। इति श्रीमदानन्दरामायणे मनोहरकाण्डे सुतीक्ष्णागस्त्यसंवादे श्रीरामकवचं सम्पूर्णम्। श्रीसीतारामस्तोत्रम्। अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्घ्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्दीवरेक्षणां चन्द्रकान्ताननाभोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूकतां चन्दनार्द्रभुजामध्यं कुङ्कुमार्द्रकुचस्थलीं चाबालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपातप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणां अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम्। अनेन स्तौति यस्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्थदाः। एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं। यः पठेत् प्रातरुत्थाय सर्वान् कामानवाप्नुयात्। यः पठेत् प्रातरुत्थाय सर्वान् कामानवाप्नुयात्। इति हनुमत्कृतसीतारामस्तोत्रं सम्पूर्णम्। अथ श्रीराम आपदुद्धारकस्तोत्रम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। नमः कोदण्डहस्ताय सन्धीकृतशराय च दण्डिताखिलदैत्याय रामायापन्निवारिणे आपन्नजनरक्षैक दीक्षायामित तेजसे नमोऽस्तु विष्णवे तुभ्यं रामायापन्निवारिणे पदाम्भोजरजस्पर्श पवित्रमुनियोषिते नमोऽस्तु सीतापतये रामायापन्निवारिणे दानवेन्द्रमहामत्त गजपञ्चास्य रूपिणे नमोऽस्तु रघुनाथाय रामायापन्निवारिणे महिषाकुचसंलग्न कुङ्कुमारुणवक्षसे नमः कल्याणरूपाय रामायापन्निवारिणे पद्मसम्भवभूतेश मुनिसंस्तुतकीर्तये नमो मार्ताण्डवंश्याय रामायापन्निवारिणे हरत्यार्तिं च लोकानां यो वा मधुनिषूदनः नमोऽस्तु हरये तुभ्यं रामायापन्निवारिणे तापकारणसंसार गजसिंहस्वरूपिणे नमो वेदान्तवेद्याय रामायापन्निवारिणे रङ्गत्तरङ्गजलधे गर्वहृच्छरधारिणे नमः प्रतापरूपाय रामायापन्निवारिणे दारोपहितचन्द्रावतंसध्यातस्वमूर्तये नमः सत्यस्वरूपाय रामायापन्निवारिणे तारानायकसङ्काश वदनाय महौजसे नमोऽस्तु ताटकाहन्द्रे रामायापन्निवारिणे रम्यसानुलसच्चित्र कूडाश्रमविहारिणे नमः सौमित्रिसेव्याय रामायापन्निवारिणे सर्वदेवहितासक्त दशाननविनाशिने नमोऽस्तु दुःखध्वंसाय रामायापन्निवारिणे रत्नसानुनिवासैक वन्द्यपादाम्बुजाय च नमस्त्रैलोक्यनाथाय रामायापन्निवारिणे संसारबन्धमोक्षैक हेतुधामप्रकाशिने नमः कलुषसंहर्त्रे रामायापन्निवारिणे पवनाशुकसंक्षिप्त मारीचादि सुरारये नमो मखपरित्रात्रे रामायापन्निवारिणे दाम्भिकेतरभक्तौख महदानन्ददायिने नमः कमलनेत्राय रामायामन्निवारिणे लोकत्रयोद्वेगकर कुम्भकर्णशिरच्छिदे नमो नीरददेहाय रामायापन्निवारिणे कागासुरैकनयन हरल्लीलास्त्रधारिणे नमो भक्तैकवेद्याय रामायापन्निवारिणे भिक्षुरूपसमाक्रान्त बलिसर्वैकसम्पदे नमो वामनरूपाय रामायापन्निवारिणे राजीवनेत्रसुस्पन्द रुचिराङ्ग सुरोचिषे नमः कैवल्यनिधये रामायापन्निवारिणे मन्दमारुतसंवीत मन्दारद्रुमवासिने नमः पल्लवपादाय रामायापन्निवारिणे श्रीकण्ठचापदलन दुरीण बलवाहवे। नमः सीतानुषक्ताय रामायापन्निवारिणे राजराजसुहृद्योषार्चितमङ्गलमूर्तये नम इक्ष्वाकुवंश्याय रामायापन्निवारिणे मञ्जुळादर्शविप्रेक्ष नोत्सुकैकविलासिने नमः पालितभक्ताय रामायापन्निवारिणे भूरिभूधरकोदण्ड मूर्तिध्येयस्वरूपिणे नमोऽस्तु तेजोनिधये रामायापन्निवारिणे योगीन्द्रहृत्सरोजात मधुपाय महात्मने नमो राजाधिराजाय रामायापन्निवारिणे भूवराहस्वरूपाय नमो भूरिप्रदायिने नमो हिरण्यगर्भाय रामायापन्निवारिणे योषाञ्जलिविनिर्मुक्त लाचाञ्चितवपुष्मते नमः सौन्दर्यनिधये रामायापन्निवारिणे नखकोटिविनिर्भिन्न दैत्याधिपतिवक्षसे नमो नृसिंहरूपाय रामायापन्निवारिणे मायामानुषदेहाय वेदोद्धरणहेतवे नमोऽस्तु मत्स्यरूपाय रामायापन्निवारिणे मितिशून्य महादिव्य महिम्ने मानितात्मने नमो ब्रह्मस्वरूपाय रामायापन्निवारिणे अहङ्कारेतरजन स्वान्तसौध विहारिणे नमोऽस्तु चित्स्वरूपाय रामायापन्निवारिणे सीतालक्ष्मणसंशोभी पार्श्वाय परमात्मने नमः पट्टाभिषिक्ताय रामायापन्निवारिणे अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ सन्नद्धः कवची खड्गी चापबाणधरो युवा तिष्ठन्ममाग्रतो नित्यं रामः पातु स लक्ष्मणः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। इमं स्तवं भगवतः पठेद्यः प्रीतमानसः प्रभाते वा प्रदोषे वा रामस्य परमात्मनः सदु तीर्त्वा भवाम्बोधि आपदत्सकलानपि रामसायुज्यमाप्नोति देवदेवप्रसादतः कारागृहादिबाधासु सम्प्राप्ते बहुसङ्गडे आपन्निवारकस्तोत्रं पठेद्यस्तु यथाविधिः संयोज्यानुष्टुभं मन्त्रम् अनुश्लोकं स्मरन् विभुं सप्ताहात् सर्वबाधाभ्यो मुच्यते नात्र संशयः 32 वारजपतः प्रत्यहं तु दृढव्रतः वैशाखे भानुमालोक्य प्रत्यहं शतसंख्यया धनवान् धनदप्रख्य स भवेनात्र संशयः बहुनात्र किमुक्तेन यं यं कामयते नरः तं तं काममवाप्नोति स्तोत्रेणानेन मानवः यन्त्रपूजाविधानेन जपहोमादितर्पणैः यस्तु कुर्वीत सहसा सर्वान् कामानवाप्नुयात् इह लोके सुखी भूत्वा परे मुक्तो भविष्यति। इह लोके सुखी भूत्वा परे मुक्तो भविष्यति। ॐ शान्ति शान्ति शान्तिः। अथ श्रीरामपञ्चरत्नस्तोत्रम्। कञ्चातपत्रायतलोचनाय कर्णावदं सोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय। विद्युन्निभाम्भोदसुविग्रहाय विद्याधरैः संस्तुतसद्गुणाय वीरावतारय विरोधिकर्त्रे नमोऽस्तु रामाय सलक्ष्मणाय। संसक्तदिव्यायुधकार्मुकाय समुद्रगर्वापहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय। पीताम्बरालङ्कृतमध्यकाय पितामहेन्द्रामरवन्दिताय पित्रे स्वभक्तस्य जनस्य मात्रे नमोऽस्तु रामाय सलक्ष्मणाय। नमो नमस्तेऽखिलपूजिताय नमो नमस्तेन्दुनिभाननाय नमो नमस्ते रघुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय। इमानि पञ्चरत्नानि त्रिसन्ध्यं यः पठेन्नरः सर्वपापविनिर्मुक्तः स याति परमां गतिम्। सर्वपापविनिर्मुक्तः स याति परमां गतिम्। इति श्रीशङ्कराचार्यविरचित श्रीरामपञ्चरत्नं सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। अथ रामायणजयमन्त्रम्। जयत्यतिबलो रामो लक्ष्मणश्च महाबलः। राजा जयति सुग्रीवो राघवेणाभिपालितः। दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः। हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः। न रावणसहस्रं मे युद्धे प्रतिबलं भवेत्। शिलाभिस्तु प्रहरतः पादवैश्च सहस्रशः। अर्धयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीम्। समृद्धार्धो गमिष्यामि मिषतां सर्वरक्षसां। समृद्धार्धो गमिष्यामि मिषतां सर्वरक्षसाम्। ॐ शान्ति शान्ति शान्तिः।